पठरामः केन्द्रीय संस्कृत विश्वविद्यालय श्री महाराजा रणजीत सिंह परिसरस्य विद्याशाखायाः शिक्षाशास्त्र विद्याशाखायाः द्वितीयवर्षस्य छात्रः अस्मि। मम अनुक्रमाङ्कः 10। मम विषयः अस्ति पाठ्यचर्या विकासस्य विविध उपागमाः। साधारणतः वयं सर्वे जानाति एव पाठ्यचर्या विकासस्य विभिन्नानि उपागमाः सन्ति। तेषां मध्ये केचन उपागमाः विषये इदानीम् अहं चर्चां कुर्मः। मुख्यतः विषयकेन्द्रिक उपागमः। अत्रैव मुख्यविचारः वर्तते ज्ञानं व्यवस्थितविषयरूपेण दातव्यम् इति एव शिक्षाः। द्वितीयं वर्तते पाठ्यवस्तु प्रधानं गणितः विज्ञान इतिहासः भाषा इत्यादयः पृथक् पृथक् खण्डेषु पठ्यन्ते। तार्किकक्रमः पाठ्यचर्या निर्माणे तार्किकक्रमः अपि अपेक्षते। यथा सरल काठिन्यं प्रति ज्ञात अज्ञातं प्रति इति विशेष्य व्यवस्था क्रियते। शिक्षकस्य भूमिका पाठ्यचर्या निर्माणे शिक्षकस्य भूमिका अपि महत्वपूर्णं वर्तते। यथा शिक्षकः विषयस्य विशेषज्ञः भवेत् इति मूल्याङ्कनं पाठ्यचर्या विकासकाले मूल्याङ्कनमपि महत्वपूर्णं पक्षम् अस्ति। विषयस्य ज्ञानं कियत् स्मृतम् अस्ति तदा आधारितम्। अत्रैव लाभः किं भविष्यति विषये गम्भीर्यं विशेषज्ञता भवति। उच्चशिक्षायै आधारः सज्जी भवति। मर्यादा किम् उपलभ्यते बालकस्य रुचिः जीवनेन सह सम्बन्धः न्यूनः। कण्ठस्थीकरणप्रणाल्याः प्रोत्साहनं विषयाणां परस्परसम्बन्धः न दृश्यते। प्रतिपादकाः पारस्परिकशिक्षा इति पर्यावरणकेन्द्रित उपागमः। अत्रैव द्वितीय उपागमः वर्तते पर्यावरणकेन्द्रिकः उपागमः। अत्र पर्यावरणकेन्द्रिक उपागमः मुख्यविचारः वर्तते बालकः स्वस्य समीपस्थात् पर्यावरणात् एव उत्तमं शिक्ष्यते। पाठ्यचर्यायाः स्थानीय परिवेशिनः सम्बन्धः भवेत्। अत्रैव विशेषतः वर्तते स्थानीया वैशिकं प्रति। प्रथमं ग्रामः उपवसनः ततः मण्डलं राज्यं देशः विश्वम् इति समग्रदृष्टिः पाठ्यचर्या विकाससमये समग्रदृष्टिः अपि अपेक्षते। पर्यावरणं प्राकृतिकं सामाजिकं सांस्कृतिकं वृक्षाः अपि उत्सवाः